मम मृतयुगा एकादशसा फलदा शुभानिर्भवतु। ॐ भूयिष्य मन्त्रस्य प्रजापतिरुषि गायत्री छन्दाग्निर्देवता व्याहृतिहोम विनियोगाः। ॐ भूस्वाहा इदमग्रहे। ॐ भुवैकेश मन्त्रस्य प्रजापतिरुषि गायत्री छन्द वायु सूर्यो देवता समसाः इदं सूर्याय। ॐ भूर्भुवस्वैकेश मन्त्रस्य प्रजापति सत्वर्णाग्नि भावय व्रतेन वसु साम स्वाहा इदमग्निवरुणाभ्य भयया भुवनाभ्य मनसा प्रजापतये स्वाहा मनसा प्रजापतये। ॐ उदिता पुरुषी भयम संवासिकं यदि सत्यं असत्यं धूम भगवती देवी स्वाहा इदं भगवती देवी। ॐ पापकारा सरस्वती वादिनो वादिनो पति धिया वसु सरस्वती पारमस्य स्वाहा।